महालक्ष्मी महामंत्र सुनते ही आपका दुश्मन दरिद्र हो जाएगा। इस धरती पर जीवित रहने के लिए सभी प्राणियों को आहार की जरूरत होती है और आहार पाने के लिए धन की जरूरत पड़ती है। भक्तों, धन अर्जित करने के लिए सही कर्म और मेहनत करना अनिवार्य होता है, लेकिन इस पृथ्वी पर कुछ ऐसे भी प्राणी पाए जाते हैं जो किसी दूसरे व्यक्ति के धन को गलत तरीके से अपने कब्जे में लेकर धनवान बनने का जघन्य अपराध कर देते हैं और उस अपराध की सजा मिलने के कारण उसे एक दिन दरिद्र होना तय माना गया है। भक्तों, आप में से कुछ ऐसे लोग होंगे जिन्हें किसी न किसी प्रकार की आर्थिक समस्या अवश्य होगी। कोई तंगी से परेशान होगा तो कोई ज्यादा खर्च से, तो किसी को अटके हुए पैसे खलते होंगे, किसी का धन कोई दुश्मन हड़प चुका होगा या हड़पने के लिए प्रयासरत होगा। वैसी स्थिति में माता लक्ष्मी का यह महामंत्र बहुत ही लाभकारी साबित होगा। भक्तों, इस महामंत्र के प्रभाव से शत्रु के साथ साथ सभी चिंताएं दूर होकर धन ऐश्वर्य की प्राप्ति एवं आर्थिक स्थिति मजबूत होने लगेगी। सिर्फ इस महामंत्र उच्चारण पाठ को सुनते समय माता लक्ष्मी का ध्यान करते हुए कर्ज एवं शत्रु बाधा से मुक्ति और धन ऐश्वर्य के साथ साथ सभी सुखों से परिपूर्ण करने की विनती मां लक्ष्मी से करते हुए संख्या के अनुसार महामंत्र उच्चारण पाठ को पूरा 108 बार सुने। माता लक्ष्मी आपकी सभी मनोकामनाओं को शीघ्र पूरा करेंगी। भक्तों, क्योंकि ये माता लक्ष्मी का बहुत ही प्रभावशाली महामंत्र है। सच्ची श्रद्धा भाव से श्रवण करें। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनाथ प्रकटिता विष्णु स्वया गेहिनी सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनाथ प्रकटिता विष्णु स्वया गेहिनी सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनाथ प्रकटिता विष्णु स्वया गेहिनी सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनाथ प्रकटिता विष्णु स्वया गेहिनी सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनाथ प्रकटिता विष्णु स्वया गेहिनी सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनाथ प्रकटिता विष्णु स्वया गेहिनी सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मंथनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मंथनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मंथनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मंथनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मंथनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मंथनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मंथनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मंथनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मंथनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी। या रक्तारुधिरांबरा हरिसखी या श्री मनोल हादिनी। या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी। या रक्तारुधिरांबरा हरिसखी या श्री मनोल हादिनी। या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी। या रक्तारुधिरांबरा हरिसखी या श्री मनोल हादिनी। या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी। या रक्तारुधिरांबरा हरिसखी या श्री मनोल हादिनी। या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी। या रक्तारुधिरांबरा हरिसखी या श्री मनोल हादिनी। या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी। या रक्तारुधिरांबरा हरिसखी या श्री मनोल हादिनी। या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी। या रक्तारुधिरांबरा हरिसखी या श्री मनोल हादिनी। या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी। या रक्तारुधिरांबरा हरिसखी या श्री मनोल हादिनी। या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासु तेजस्विनी। या रक्तारुधिरांबरा हरिसखी या श्री मनोल हादिनी। या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा। रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासुतेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासुतेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासुतेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासुतेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासुतेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासुतेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासुतेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासुतेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासुतेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रगटिता विष्णु स्वया गेहिनी। सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रगटिता विष्णु स्वया गेहिनी। सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रगटिता विष्णु स्वया गेहिनी। सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रगटिता विष्णु स्वया गेहिनी। सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रगटिता विष्णु स्वया गेहिनी। सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रगटिता विष्णु स्वया गेहिनी। सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रगटिता विष्णु स्वया गेहिनी। सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रगटिता विष्णु स्वया गेहिनी। सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रगटिता विष्णु स्वया गेहिनी। सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी। या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी। या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी। या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी। या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी। या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी। या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी। या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी। या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी। या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी। या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी। या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी। या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी। या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी। या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी। या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी। या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलासिनी चण्डासु तेजस्विनी। या रक्तारुधिराम्बरा हरिसखी या श्रीमनोल्हादिनी। या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलसिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलसिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलसिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलसिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलसिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलसिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलसिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलसिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्ताम्बुजवासिनी विलसिनी चण्डासुतेजस्विनी या रक्तारुधिराम्बर हरिसखी या श्रीमनोल्हादिनी या रत्नाकर मन्थनात् प्रकटिता विष्णु स्वया गेहिनी सा मां पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिन्ताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासुतेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। या रक्तांबुजवासिनी विलासिनी चंडासुतेजस्विनी या रक्तारुधिरांबरा हरिसखी या श्री मनोल्हादिनी या रत्नाकर मंथनात प्रगटिता विष्णु स्वया गेहिनी। सामा पातु मनोरमा भगवती लक्ष्मी च पद्मावती। ॐ ह्रीं श्री क्रीं क्लीं श्री लक्ष्मी मम गृहे धन पूरये चिंताएं दूरये दूरये स्वाहा। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए माता लक्ष्मी पर भरोसा रखें। माता आपके सभी शत्रुओं को आपसे दूर करके सभी मनोकामनाओं की पूर्ति एवं आर्थिक स्थिति मजबूत बहुत जल्द करेंगी भक्तों।